राष्ट्रीय उपाध्यक्ष अहम अति प्रसन्नः रामचन्द्रस्य उपरि एतत् शिबिरम् एतत् मासं तु रामचन्द्रस्य मासं भारतवर्षस्य गौरवस्य मासं वयं सौभाग्यशालिनः स्मः यत् अस्मिन् शिबिरे वयम् अस्मः। ये सदस्याः अस्मिन् शिबिरे सन्ति ते तु राम प्रतिष्ठायाः कृते पूर्णरूपेण हृदयेन स्मरणं कुर्वन्ति इति सौभाग्यः। अस्मिन् शिबिरे सदस्याः अपि सुन्दरं सर्वं सुन्दरम्। अतः रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पते नमः इति तु अस्माकं कृते गौरवस्य विषयः। षोडशशिबिरः निरन्तरं षोडशशिबिरः अनेके सदस्याः अत्र सन्ति ये प्रथम शिबिरतः एव षोडशशिबिरपर्यन्तं निरन्तरं शिबिरे आगच्छन्ति आगत्य संस्कृतवदनस्य कृते प्रयासं कुर्वन्ति इति सौभाग्यः। इतः अनन्तरं वयं जानीमः अतिथि देवो भव। अतिथीनां स्वागतम् अस्माकं संस्कारः अस्माकं संस्कृति। वयं भारतीयाः स्मः अतः भारतीयानां कृते पूर्वसंस्कारः एव आवश्यकम्। अतएव अहम् अस्य संस्थानस्य अभियानस्य आन्दोलनस्य नमो नमः नमो नमः नमो नमः डिम्पल महोदय नमो नमः। अतएव अस्य संस्थानस्य राष्ट्रीय संयोजिका डॉक्टर रागिनी वर्मा महोदयं प्रति अहम् अनुरोधं करोमि। ये रागिनी वर्मा महोदयाः विशेषता निरन्तरं शिबिरे आगच्छन्ति न केवलम् आगच्छन्ति केन प्रकारेण शिबिर सञ्चालनं भविष्यति आर्थिकरूपेण अपि सहयोगं कुर्वन्ति एताः महोदयाः। न केवलम् आर्थिकरूपेण शारीरिकरूपेण अपि सर्वदा चिन्तनं महाविद्यालये विद्यालये केन प्रकारेण संस्कृतभाषायाः उत्थानं भविष्यति संस्कृतभाषायाः कृते वयं किं कर्तुं शक्नुमः सर्वदा मया सह वार्तालापं करोति। अहं हृदयेन स्वागतं करोमि। रागिनी वर्मा महोदयं प्रति अनुरोधं करोमि सदस्यानां अतिथीनां कृते स्वागत भाषण स्वविचारं प्रकटीकरिष्यति। डॉक्टर रागिनी वर्मा महोदया संस्कृत विभागाध्यक्ष गंगा देवी महाविद्यालय पाटलिपुत्रम राष्ट्रीय संयोजिका। सर्वेषां कृते नमो नमः। चरितं रघुनाथस्य शतकोटि प्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं वन्दे श्रीराम परमेश्वरम्। एकम सूचना रागिनी वर्मा महोदया अस्माकं मध्ये पूर्व हिंदी विभागाध्यक्ष रांची विश्वविद्यालयस्य प्रोफेसर जंग बहादुर पांडे महोदय अस्माकं मध्ये सन्ति। अहं हृदयेन स्वागतं करोमि। एते महोदयाः न केवलं हिंदी भाषायाम् अपि तु संस्कृत भाषायां कृते सर्वदा कार्यं कुर्वन्ति। अहं हृदयेन स्वागतं करोमि रागिनी वर्मा महोदया। आर्तिदेवानां पूज्यवत् ममापि पूज्य हे राम त्वां वन्दे सूर्यवंशो भवाय परमानंद दात्रे हनुमत स्वामिने तुभ्यं वन्दे विश्वामित्र गुरो यक्ष रक्षकं शिवधनुष भंजकं त्वां नमस्करोमि पितृवचन पालकं तपोवने विहारिणम् अहिल्या कष्ट निवारकं त्वां वन्दे माया मृग विदारकं जटायु मोक्षदं बाले रुद्धारकं त्वां नमामि वानराणां मित्रं हनुमत प्रेमिणः श्रीरामं वन्दे समुद्रसेतो निर्मातारं रावणं वंश मर्दकं सीतोद्धारकं त्वां प्रणमामि
अयोध्यायाः शिरोमणिं राज्यपालकं दीनबन्धु त्वामाश्रीरामनवमी पृथ्वीमारहारकं प्रजामविनाशकं मातृप्रेमिणं त्वां रामेश्वरं स्तौमि। हे राम सर्वदा अस्मान् रक्ष सद्बुद्धिं देहि इति। जय श्री राम। अभिवादये। परम आदरणीय उद्घाटनकर्ता डॉक्टर अनिल कुमार सिंह महोदय, विशेष सचिव गृह विभाग, प्रधान संरक्षक उत्तर प्रदेश, भवान संस्कृत संभाषणं शिविर सदस्यानां कृते सर्वदा उत्साहवर्धनं करोति। अहं हृदयेन भवतः स्वागतं करोमि। मुख्य अतिथि श्री धर्मेंद्र पति त्रिपाठी महोदय, संयुक्त पेंशन भवान संयुक्त पेंशन उत्तर प्रदेश भवतः अहं स्वागतं करोमि। मुख्य अतिथि प्रोफेसर लक्ष्मी नारायण सिंह महोदय, संस्कृत विभागाध्यक्ष, पटना विश्वविद्यालय, अहं भवतः हृदयेन स्वागतं करोमि। मुख्य वक्ता श्री शैलेंद्र सिन्हा महोदय, वरिष्ठ संस्कृत प्रचारक संरक्षक, हम भवतः स्वागतं करोमि। विशिष्ट अतिथि डॉक्टर अनिल कुमार चौबे महोदय, वरिष्ठ संस्कृत प्रचारक, श्री महेश मिश्र महोदय, वरिष्ठ प्रचारक साहित्य च अहम् अभिनंदनं करोमि, स्वागतं करोमि। डॉक्टर हरीश दास महोदय, संस्कृत विभाग, पटना विश्वविद्यालय, अहं हृदयेन स्वागतं करोमि। डॉक्टर मुकेश कुमार ओझा महोदय, राष्ट्रीय अध्यक्ष आधुनिको भव संस्कृत वद महासचिव विहार संस्कृत संजीवन समाज पटना, अहं हृदयेन भवतः स्वागतं करोमि। श्री पिंटू कुमार महोदय, राष्ट्रीय संयोजक आधुनिको भव संस्कृत वद, अहं भवतः हृदयेन स्वागतं करोमि। श्री उग्र नारायण झा, वरिष्ठ संस्कृत प्रचारक, अहं हृदयेन स्वागतं करोमि। अहं संस्कृत संभाषणं शिविरं सदस्यानां, संस्कृत अनुरागिणां, अन्य अतिथीनां सर्वेषाम् अहं स्वागतं करोमि, अभिनन्दनं करोमि। अद्य आधुनिको भव संस्कृत वद अभियाने अंतर्गते मर्यादा पुरुषोत्तम प्रभु श्री रामस्य स्मृतौ संस्कृत स्मृतौ अंतरराष्ट्रीय 10 दिवसात्मक निरन्तरं 16 संस्कृत संभाषणं शिविरस्य उद्घाटन समारोह अस्ति। अद्य श्रीराम चंद्र भगवान उपरि चर्चा चलति। श्री रामचंद्र भगवत नारायणस्य दशसु अवतारेषु सप्तम अस्ति। सूर्यवंश उत्पन्नो अयं दशरथस्य पुत्र आसीत्। भगवान नारायण त्रेतायुगे श्री रामचंद्र रूपेण अवतारं गृहीतवान्।
रामायणस्य कथा नायकः श्रीराम अस्ति। स अवतार पुरुष इति रामायणे चित्रितः श्रीराम अयोध्यापति अयोध्यापतिस्य अयोध्याधिपस्य दशरथस्य अन्यतम प्रीतिपात्र श्रीराम अस्ति। एषः सद्गुणानां साकार रूप आसीत्। दशरथस्य त्रिषु पत्नीषु अन्यतमा कैकेयी दशरथेन दत्तेन वरद्वारा रामवनं प्रेषयति। रामः अपि राज्याभिषेकं विहाय वनगमनाय सिद्धं भवति। यदा वनवासे भवति तदैव राक्षसं रावणं मारयति। अयोध्या चक्रवर्ती सम्राट दशरथ आसीत्। तस्य तिस्रः पत्न्यः आसन्, परं स दशरथः निपुत्रो आसीत्। अतः पुत्र प्राप्त्यर्थं दशरथः पुत्रकामेष्टि यजनं कृतवान्। तत्फलत्वेन श्रीरामचन्द्र कौशल्यायां गर्भान्बुधौ चैत्र शुक्ल नवम्यां पुनर्वसु नक्षत्रे जन्म प्राप्तवान्। सुमित्रायाः द्वौ पुत्रौ लक्ष्मण शत्रुघ्न च तथैव कैकेय्याः भरतः जन्म लब्धवन्तः। चत्वारः बालकाः अतीव बुद्धिमन्तः आसन्। रामबलात् एव शान्तः वीरः च आसीत्। स सदैव जीवनं मर्यादायाः कृते सर्वोच्च स्थानं दत्तवान्। अतएव स मर्यादा पुरुषोत्तम श्रीराम नाम्ना प्रसिद्ध आसीत्। तस्य राज्य न्यायपूर्ण प्रजाया सदैव हितचिन्तकः आसीत्। अतः सर्वे अद्यापि भारते सुराज्यस्य परिकल्पनां ये कुर्वन्ति तदा रामराज्यस्य विषये वदन्ति। सदैव धर्ममनुचारिणः त्रयः भ्रातरः अपि वसिष्ठ ऋषे समीपे सुंदरम अति सुंदरम। श्रीराम बाले एव महती साधनाम् अकरोत्। नमो नमः। अति सुंदरम अति संभवती न भवन्तः पश्यन्तु केन प्रकारेण राज्ञी वर्मा महोदया सरल रूपेण रामस्य गुणगानं रामस्य चरितं प्रस्तुतवती। नूतन सदस्यानां कृते एका सूचना, यदि न अवगच्छन्ति तर्हि चिन्ता न करणीया। अद्य उद्घाटन समारोहः अस्ति। उद्घाटन मध्ये सर्वे विशिष्ट अतिथयः संस्कृते वदन्ति। संस्कृत वदनस्य कृते अयिभो प्रथम श्रवणं श्रुत्वा श्रुत्वा अनुकरणं करणीयम्। अवगमनस्य कृते प्रयासः करणीयः। शिबिरं तु स्वप्रारम्भं भविष्यति। अद्य तु मात्र उद्घाटन समारोहः। अतएव ये नूतन सदस्याः सन्ति, प्रथम शिबिरे आगतवन्तः सन्ति या द्वितीय शिबिरे सन्ति, कदापि चिन्ता न करणीया। जनाः वदन्ति कारणं संस्कृत संभाषण शिबिरे संस्कृते वार्तालापं न, तर्हि किम् अन्य भाषा तर्हि तु सुन्दरं न। कारणं शिबिरस्य नाम अस्ति संस्कृत संभाषण शिबिरम्, अंतरराष्ट्रीय संस्कृत संभाषण शिबिरम्। अतएव श्रवणं श्रुत्वा श्रुत्वा अनुकरणं कृत्वा कृत्वा वयं शनैः शनैः अवश्यमेव वदिष्यामः।
अतएव नूतन सदस्याः कृते नम्र निवेदनम् अद्य आधारे एव न चिन्तनम् अद्य तु कष्टकारकम् अस्ति, सर्वे वदन्ति अहं न अवगच्छामि, अतएव कदापि न गमिष्यामि, निर्णयम् अद्य न करणीयम्। स्वपरिचय भविष्यति, सरल रूपेण पाठदानं भविष्यति, अति सरल रूपेण भवति। सनहि कन्या सनहि पंथा सनहि पर्वत लंघनम सनहि विद्या सनहि वित्तम पंच एतानि भवति सनहि सनहि। ऐ भो सदस्याः, अद्य तु उद्घाटन समारोहः। उद्घाटन समारोहे कदापि न चिंता करणीया अहम अवगच्छामि वा न अवगच्छामि। प्रथम शिविरे तु श्रवणस्य महत्त्वम्। यदि वयं श्रवणं करिष्यामः तर्हि शनैः शनैः वदनस्य कृते आधारः मिलति। केन प्रकारेण रागिनी वर्मा महोदया उक्तवती, केन प्रकारेण पिंटू महोदय राष्ट्रीय संयोजकः सञ्चालनं करोति, केन प्रकारेण संस्कृत संगठन निर्माणम् अभवत्। अस्य शिविरस्य एकमात्र विशेषता अस्ति, वयं संस्कृतज्ञाः संस्कृतप्रेमिणः संगठने मध्ये वयं मिलित्वा संस्कृत भाषायाः कृते कार्यं करिष्यामः कुर्मः इति भावः अस्माकं मध्ये अस्ति। अस्य कार्यक्रमस्य राष्ट्रीय उपाध्यक्ष अहम् इच्छामि, किञ्चित् कार्यम् अस्ति, अतएव अहम् इच्छामि उग्रनारायण झा महोदय सर्वप्रथमः स्वविचारं प्रकटीकरिष्यति। अस्माकं मध्ये शैलेन्द्र सिन्हा महोदय अपि अस्ति, ये निरन्तरं संस्कृत भाषायाः कृते कार्यं कुर्वन्ति। अन्य अपि सदस्याः, तदनन्तरं जंग बहादुर पांडे महोदय अपि विचारं प्रकटीकरिष्यति। एतेन प्रकारेण शनैः शनैः भवन्तः सर्वे सदस्याः ध्यानं दत्त्वा शृण्वन्तु इति अस्माकं कृते गौरवस्य विषयः। रामचन्द्रस्य उपरि विशिष्ट स्थानम् अस्ति जंग बहादुर पांडे महोदय। अस्माकं मध्ये अति सम्यक् रूपेण विचारं प्रकटीकरिष्यन्ति एते महोदया। अहं विशेष रूपेण अनुरोधं कृतवान् अस्मि। अतएव अद्य गौरवस्य विषयः। अनेके विद्वांसः सन्ति अस्माकं मध्ये, अतएव शिविर सदस्याः ध्यानं दत्त्वा शृण्वन्तु। कारणं यदि वयं श्रवणं करिष्यामः तर्हि तु वक्तुं शक्नुमः। इतः पूर्वम् अहम् इच्छामि स्वागत एक गीतं मनीषा बोधरा गायति। स्वागत गीतं, यह स्वागतं या कोऽपि स्वागत गीतम् एकं प्रस्तुति अभवत् पूर्वं। मनीषा बोधरा गीतवती वा अन्य? अद्य तु न गीतवान् कोऽपि। कोऽपि इतः पूर्वं गीतवान् पिंटू महोदय जानाति स्वागत गीतं कः वा का प्रस्तुति कृत? मनीषा बोधरा तु सम्यक् रूपेण करोति वा? यच्छति महोदय? मनीषा बोधरा आम् महोदय। करोतु, स्वागत गीतं तु आवश्यकम्। तदनन्तरं उग्रनारायण झा महोदयस्य विचारं भविष्यति संक्षिप्त रूपेण। सर्वेषां कृते नमो नमः। प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम्। प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम्। शब्दपुष्पैराचरामः शब्दपुष्पैराचरामः श्रीमतामभिनन्दनम्। प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम्। अतिथिदेवा वयं हृदयं सभाजनपात्रं विधाय। अतिथिदेवा वयं हृदयं सभाजनपात्रं विधाय। प्रीतिकुङ्कुमक्षतैर्भावै समं तस्मिन् निधाय। नयनदीपैर्वयं कुर्मो मतिमतां नीराजनम्। नयनदीपैर्वयं कुर्मो
प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम् प्रणतिभावैर्व्याहरामः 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 स्वागतं शुभवन्दनम्। धन्यवाद महोदय। अति सुंदरम केन प्रकारेण सस्वर रूपेण मनीषा बोधरा गीतवती। ऐसा झारखंड प्रतिनिधि सह संयोजिका झारखंडतः अस्ति हृदयेन गीतवती अहम अति प्रसन्नः। इतः अनन्तरं संक्षिप्त रूपेण विचारं प्रकटीकरिष्यति उग्रनारायण झा महोदय। अच्छा, एका अस्ति विजय लक्ष्मी वाजपेयी महोदय। कुतः अस्ति भवती? हस्तम् उत्थापयति बारम्बारं न। लक्ष्मी विजय लक्ष्मी सिलचरतः अस्ति, सिलचर असमतः अस्ति महोदय। हस्तं कथम् उत्थापयति? त्रुटिद्वारेण भवति। ओ, त्रुटिद्वारेण भवति। सुन्दरम्। उग्रनारायण झा महोदय। अद्य अस्माकं सर्वत्र संस्कृतं बिहार संस्कृत संजीवन समाज अंतर्गते आधुनिको भव संस्कृतं वद अभियानस्य मर्यादा पुरुषोत्तम प्रभु श्री रामस्य स्मृतो अंतर्राष्ट्रीय षोडश शिबिरस्य प्रथम दिवसः अस्ति। अहं सर्वेषां कृते, सर्वेषां विदुषां गुरूणां कृते नमस्कारं करोमि। श्री सीताराम चंद्राभ्यां नमः। यन्मायावस्वर्ति विश्वम् अखिलं ब्रह्मादिदेवासुरा यत् सत्तादेव भाति शकलं रज्जो यथार्हेमृमः यत्पाद प्लवम् एकम् एव हि भवाम्बोधि अस्तिशाम्बता वन्देऽहं तं शेष कारणापरं रामाख्यम् ईशं हरिम्। भवानी शंकरो वंदे श्रद्धा विश्वास रूपिणो याभ्यां विना न पश्यन्ते सिद्धः स्वान्तः अस्थम ईश्वरम्। अद्य अहं महर्षि वाल्मीकि प्रणीतं रामायणस्य धीरोदात्त नायकः मर्यादा पुरुषोत्तम यत् ब्रह्मांड नायकः भगवान श्री रामचंद्रस्य आदर्श चरितम् उपरि किंचित् वक्तुम् इच्छामि। वाल्मीकि रामायण अंतर्गते भगवान रामचंद्रस्य जीवनस्य उद्यातं चित्रणम् अभवत्। महाकवि वाल्मीकि स्वयं रामायणस्य रचना प्रसिद्ध कथानुसारेण क्रौञ्चस्य करुण व्यथा तः प्रारंभम् अभवत्। यथा मा निषाद प्रतिष्ठां त्वमगमः शाश्वती समा यत् क्रौच मिथुनादेकं वधी काम मोहिताम्। यत्र श्लोकात् अंतर्गते शोकः सन्निविष्टः अस्ति तथा रामचंद्रस्य जीवने अपि सर्वदा शोकः अस्ति। किन्तु रामचंद्रस्य चरितम् अति उदात्तं कारणस्य वाल्मीकि रामायणस्य प्रथम श्लोकः अस्ति तपः स्वाध्याय निरतं तपस्वी वाग्विदम्बरं नारदं परिप्रच्छ वाल्मीकि मुनिपुंगवम्। यथा महाकवि वाल्मीकि रामस्य चरितस्य प्रति रामायणं रचितवान्। प्रथम महाकवि अस्माकं संस्कृत वाङ्मयस्य
अभवत् तथा भगवान राम ब्रह्मांडस्य महापुरुषः अस्ति। रामचंद्र प्रति किंचित विद्वांसः कथितवान् रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेद वेदांग तत्त्वज्ञो धनुर्वेदे च निश्चिता। एवं प्रकारेण रामस्य चरित्रम् उदात्तम् अस्ति। यथा बालकांडतः युद्धकांड पर्यन्तं जीवनस्य विभिन्न स्थाने अति कष्टं ग्रहणं कृत्वा स्वमुखारविन्दे तस्य कारणात् प्रति चिन्तनं न कृतवान्। यथा कथचिन्तदुपकारेण कृते नैनकं तुष्यति न तस्माद्यपकारणं शतम्याप्तत्वया। रामः सर्वदा सत्यं वदति दधान्यं प्रति गृहाज्ञानं ब्रूयात् किंचित् प्रियम् अपिर्जीवितं हेतुर्वा रामः सत्यपराक्रमः। यथा सीता प्रति रामस्य उद्बोधनम् अस्ति इति स्त्री प्राणेष्ठेति कारुण्यादाश्रितेत्यानुसंसृजतः पत्नी नष्टेति शोकेन प्रियेति मदनेन च। एवं प्रकारेण रामस्य भ्रातृप्रेमस्य उदात्त भावस्य परिदर्शनं यथा लक्ष्मण शक्तिवानेन मूर्छितम् अभवत् तस्मिन् काले हृदयगत अभिव्यक्ति भाव अभिव्यक्तं कृतवन्तः। देशे देशे कलत्राणि देशे देशे च बान्धवा तं तु देशं न पश्यामि यत्र भ्राता सहोदरा। एवं प्रकारेण रावणस्य वध प्रसंगे विभीषणेन सह कथितवन्तः मरणान्तानि वैराणि निभृतं न प्रयोजनं क्रियताम् अस्य संस्कारो माम अप्येषः यथा तव। रामस्य उदात्त चरित्रस्य अंकनं वाल्मीकि रामायण अंतर्गते यस्मिन् भावे अभवत् तस्मिन् भावे भारतीय संस्कृत वाङ्मय अंतर्गते केचन कोऽपि कवि न कर्तुं शक्नुमः। सत्यं राक्षस राजेन्द्रः यह कथनम् अस्ति अंजनानंदनस्य सीताया तथा रावणस्य सम्मुखे। सत्यं राक्षस राजेन्द्रः शृणुष्व वचनं मम रामदासस्य दूतस्य वानरस्य अवशेषतः। रामस्य प्रति स्वयं अंजना नंदनं कथितवन्तः सर्वान् लोकान् सुसंसृत्य सम्भूतान् सचराचरन् पुनरेव तया संसृष्टु शक्तो रामो महायशा। चरितं रघुनाथस्य शतकोटि प्रविस्तरम् एकैकम् अक्षरं पूषां महापातकनाशनम्। अत्रहं केवलं भजनं भावबीजानाम् अर्जनं सुख संपदां तर्जनं यमदूतानां राम रामेति गर्जनम्। राम रामेति रामे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। कौशिक मुनि कथितवन्तः अहम एकः शब्दः हिंदी शब्दस्य प्रयोगं कर्तुम् इच्छामि। जेहि दिन राम जन्म श्रुति गावहि तीरथ सकल जहां चली आवहि। रामस्य चरित्र अंतर्गते राम शास्त्र भृताम्यहम् यस्मात् अक्षरं
अतितो अहम क्षरादपि चोत्तमः अतो अस्मि लोके वेदे च प्रथितः पुरुषोत्तमः। एवं प्रकारेण अस्माकं भारतीय संस्कृत वाङ्मय अंतर्गते न केवलम् अपितु भारतीय जनानां जन जनस्य प्रति भगवान रामचंद्र मर्यादा पुरुषोत्तस्य उपकार अद्य पर्यन्तं समाजोपरि अस्ति। तस्मिन् कारणात् अहं सर्वप्रथम नमां करोमि रामचंद्राय नमः। सर्वेषां कृते जयतु भारतं जयतु संस्कृतम्। अति सुंदरम संक्षिप्त रूपेण उग्रनारायण झा महोदय सरल रूपेण विचारं प्रकटीकृतवान्। अतएव इति गौरवस्य विषयः ये अयोध्यां 22 जनवरी न गमिष्यन्ति तेषां कृते तु शिबिरम् अति लाभप्रदः इति अस्माकं कृते गौरवस्य विषयः। शिबिर अन्तर्जालीय द्वारेण वयं रामस्य गुणानां चर्चाम् अत्र कुर्मः। अतएव अस्माक ये सदस्याः सन्ति अस्मिन् शिबिरे ते तु सौभाग्यशालिनः सन्ति। कारणम् अत्र प्रतिदिनं न केवलं संस्कृतवदनस्य कृते ज्ञानं मिलिष्यति अपि तु रामस्य उपरि चर्चा अपि भविष्यति। अतएव वयं सर्वे गर्वान्विताः भविष्यामः। इतः अनन्तरम् अस्माकं मध्ये अहं जानामि पिंटू महोदय कथिष्यति के विशिष्ट अतिथयः अस्माकं मध्ये सन्ति। एकवारं पुनः स्वागतम्। महोदय सम्प्रति श्री शैलेन्द्र सिन्हा महोदय अस्ति, अस्माकं मध्ये दीपी त्रिपाठी महोदय अस्ति, दीपेन्द्र आर्य, दीपी त्रिपाठी, धर्मेन्द्रपति त्रिपाठी महोदय, जंग बहादुर पांडे महोदय अस्ति। अन्य हरीश दास महोदय, हरीश दास महोदय तो न आगतवान् सम्प्रति नास्ति। सुन्दरम्। इतः अनन्तरम् अहम् इच्छामि अस्माकं मध्ये जंग बहादुर पांडे महोदयस्य रामस्य उपरि विशेष विश्लेषणम् अस्ति। रामस्य उपरि एते महोदयाः सर्वदा चर्चा कुर्वन्ति। अतः मम इच्छा जंग बहादुर पांडे महोदय विशिष्ट अतिथिरूपेण स्वविचारं प्रकटीकरिष्यन्ति। एते महोदयाः रांची विश्वविद्यालयस्य संस्कृत विभागाध्यक्ष पूर्व विभागाध्यक्ष सम्प्रति अवकाश प्राप्तं कृतवान्। अनेके संस्थातः एते महोदयाः संयोजिताः सन्ति। न केवलं हिंदी अपि तु संस्कृत भाषायाः उत्थानस्य कृते एते महोदयाः सर्वदा कार्यं कुर्वन्ति। अहं हृदयेन स्वागतं करोमि। आगत्य स्वविचारं प्रकटीकरोतु प्रोफेसर जंग बहादुर पांडे महोदय। नमस्कारम। लोकाभिरामं रणरंगधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। श्रीरामचन्द्रं शरणं प्रपद्ये। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। भवं भवानी सहितं नमामि। मनोजवमुमा ऋततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वा नरयूतमुख्यं श्रीरामदूतं शरणं प्रपद्ये। श्रीरामदूतं शरणं प्रपद्ये। अतुलित बलधामं हेमशैलाभ्यदेहं दनुजवन कृशानुं ज्ञानिनामग्रगण्यं सकल गुण निधानं वानरायणमधीशं रघुपति प्रिय भक्तं वातजातं नमामि। रघुपति प्रिय भक्तं
वातजातं नमामि वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। परमादरणीय मुकेश ओझा महोदया, सर्वे मुख्य अतिथि, विशिष्ट अतिथि, प्रतिनिधि, अहम नव नूतन वर्षे प्रणयोमहम्। अस्य विषये राम कथा अस्ति। आदि कवि वाल्मीकि राम का कथा से आदि कवि भवति इह सुकुले वाङ्मये महाकवे वाल्मीकि राम वियन्ति तरणिरिव विद्योतेतराम उत्तर रामचरिते इति तथ्यं प्रतिपाद्यते कि आदि काव्य मिदं 400 पुरा वाल्मीकिना कृतम्। पुण्यसलिला तमसा तटे क्रौंचवध अवलोकस्य तस्य महाकवे सहसा कारुण्यपूर्णा तेजोमयी वाणी वाक् प्रस्फुरत् मा निषाद प्रतिष्ठाम् त्वं गमः शाश्वती समा यत् क्रौच्य मिथुनादेकम् अवधिकाम मोहितम्। तत्कालारंभे भारतीय वाङ्मय लौकिक भाव पिता राम कथा मूला रामायण चरित प्रसृता। रामायणस्य महत्वम् अधिकं भवति। महाकाव्यमिदं रामायणं विशिष्टेन भाषाया माधुर्य प्रसाद गुण समन्वितेन रचना शैल्या प्राञ्जलतया भवानां मनोहारिणा विवृता सर्वेषां रसानां यथास्थानम् उपन्यात् भारतीयायाः संस्कृते विशदं विवरणात् अलंकाराणां सुनियोजन मार्मिक भावाच्य व्यंजनेन सुनियोजन छन्दसा संगीतात्मकता इति भवति। रामायण वाल्मीकि से रामायण आदि काव्य संस्कृत वाङ्मय अस्ति। अहम् अधिकं न वदामि इति सर्वेषां मंगलं करोमि। सर्वेषां मंगलं भवतु, सर्वेषां कल्याणं भवतु, सर्वेषां शुभं भवतु। जयतु संस्कृतं, जयतु भारतम्। अति सुंदरम संक्षिप्त रूपेण जंग बहादुर पांडे महोदय पूर्व विभागाध्यक्ष रांची विश्वविद्यालयस्य हिंदी विभागस्य अहं हृदयेन न आभारी अस्मि। ये महोदय आगत्य स्वविचारं सम्यक् रूपेण प्रस्तुतीकृतवान्। इतः अनन्तरम् इति सौभाग्यः मम मित्रं न श्री धर्मेन्द्रपति त्रिपाठी महोदय भारतीय प्रशासनिक सेवायाम् एते महोदयाः सन्ति। संयुक्त निदेशक पदे अस्ति, परंतु मया सह पठितवान् पटना विश्वविद्यालये। अहम् आह्वानं करोमि धर्मेन्द्रपति त्रिपाठी महोदय भारतीय प्रशासनिक सेवा आगत्य स्वविचारं प्रकटीकरोतु। नमो नमः, हृदयेन स्वागतम्। सर्वेषां कृते नमो नमः। नमो नमः। महोदय, अद्य मर्यादा पुरुषोत्तम श्रीराम स्मृति अंतर्जालीय 10 दिवसात्मक अंतरराष्ट्रीय संस्कृत संभाषण शिविरे वयं सर्वे संस्कृतानुरागिणः प्रतिभागयामः
इति अत्यंत हर्षस्य विषयः। मम सौभाग्यमिदं यत् अद्य अहं सर्वे विद्वज्जनाः समक्षे अन्तर्जालीय माध्यमेन किञ्चित् वक्तुम् इच्छामि। अद्य उत्तर प्रदेशे तु अयोध्यां नगरे केवलं च दूरदर्शने यत्र तत्र सर्वत्र चैनले तु अयोध्याम् अयोध्याम् इति वयं सर्वे गौरवस्य अनुभवं करिष्यामः यत् लक्ष्मणपुर्यां समीपे तु अयोध्यानगर्यां उत्सवस्य वातावरणः सम्प्रति लक्ष्यते। महर्षि वाल्मीकिना विरचितं रामायणं महाकाव्यम् अस्ति। सर्वे जानन्ति इत्येतत् आदिकाव्यनाम्ना प्रख्यातं। वाल्मीकि चास्य प्रणेता दशरथात्मज श्रीरामस्य नायकः। स सर्वगुणसम्पन्नो पृथिव्यां धर्मस्य रक्षिता आसीत्। धर्मस्य जयः अधर्मस्य नाशः इति रामायणस्य सन्देशः। प्राचीनग्रन्थः इतिहासग्रन्थो वा इति पुराणं काव्यं लक्षणैः सम्पन्नम्, अतः महाकाव्यम् अस्ति रामायणम्। रामायणस्य साहित्यिकं काव्यगतं सौन्दर्यं तु नितान्त अवर्णनीयं विद्यते, तत्र न सन्देहः। प्राकृतिक वर्णन रूपे अत्र वन नदी पर्वत सूर्योदय चंद्रोदय समुद्रादीनां मनोहारी सौंदर्यपूर्णं वर्णनं विद्यते। संस्कृत साहित्ये रामायणवत् प्रसिद्धः लोकप्रियश्च अन्य ग्रन्थः नास्तीति वक्तुं शक्यते। अद्य अहम् अधिकं वक्तुं न इच्छामि, कारणं यत् सर्वे विद्वज्जनाः वदिष्यन्ति अद्य। अतः अहं एकं संस्कृतस्य एकं इच्छामि, एकम् अपीलं कर्तुं, यत् शनैः शनैः सर्वे जनाः वक्तुं शक्नुमः। शनैः शनैः स्वभाषा न तु पुस्तकीय भाषा प्रयोगः। अहं तु पाठन कार्ये नास्मि। अहं तु प्रशासनिक अधिकारी, किन्तु मम लक्ष्यः यत् शिबिरे अहं प्रतिभागं करोमि, कारणं यत् अहम् इच्छामि कि यत् अहं स्वभाषायां किञ्चित् शनैः वक्तुं शक्नोमि। अहं जानामि यत् अहं शुद्धम् अशुद्धं वा वदामि। अहम् आङ्ग्लभाषायां तु फ्लुएंट वक्तुं शक्नोमि, किन्तु संस्कृत भाषायां शनैः। किन्तु अहं प्रयासं करोमि। पुनः नमस्करोमि।
जयतु संस्कृतं, जयतु भारतम्। धन्यवादः महोदय। अति सुंदरम, भवान सम्यक् वदति, है ना। केवलम एक शिविरं पूर्वं कृतवान् अस्ति, परन्तु शनैः शनैः वदति, परन्तु सुंदरं वदति। पूर्व अपेक्षा परिवर्तनम् अपि अस्ति। अतः इति गौरवस्य विषयः। भारतीय प्रशासनिक सेवायां भूत्वा अपि भवतः हृदये संस्कृतं प्रति अपार श्रद्धा अस्ति इति गौरवस्य विषयः। शिविर सदस्यानां कृते अनुकरणस्य विषयः। भवन्तः पश्यन्तु, एते महोदयाः श्री धर्मेन्द्रपति त्रिपाठी महोदयः केन प्रकारेण सरलरूपेण सम्यक् रूपेण विचारं रामचन्द्रस्य उपरि कृतवान्। अतएव कृते प्रयत्ने किं न लभेत। वयं हृदयेन यदि प्रयासं करिष्यामः तर्हि महोदयः सम्यक् कथितवान्, वयं सर्वे वक्तुं शक्नुमः संस्कृतम्। सुरससुबोधा विश्वमनोज्ञा ललिता हृदया रमणीया अमृतवाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना। अयि भो सदस्या, एषा भाषा कठिना नास्ति। अद्य प्रमाणितम् अभवत् 16 शिविरे सदस्याः सर्वाधिकाः सन्ति। प्रथम शिविरतः 16 शिविर पर्यन्त मध्ये अस्मिन् शिविरे एव सर्वाधिक सदस्याः। कारणं किम्? प्रभु रामचन्द्रस्य उपरि शिविरं चलति। वयं सर्वे ईश्वरस्य नमामः, ईश्वरं नमस्कारं कुर्मः। अयोध्यायां तु प्राण प्रतिष्ठा भवति। धर्मेन्द्रपति त्रिपाठी महोदयस्य तत्र तु सहयोगः अस्ति। संपूर्ण वातावरण उत्तर प्रदेशे राममय अस्ति। न केवलम् उत्तर प्रदेशे भो, संपूर्ण संसारे, संपूर्ण विश्वे, संपूर्ण भारतवर्षे राममय अभवत्। अतएव इति अस्माकं कृते गौरवस्य विषयः। अन्तर्जालीय द्वारेण एव रामचन्द्रस्य उपरि शिविरं चलति। वयं संस्कृतवदनस्य कृते प्रयासं करिष्यामः, स रामचन्द्रस्य गुणगानम् अपि करिष्यामः इति गौरवस्य विषयः। अतएव ये सदस्याः सन्ति ते तु सौभाग्यशालिनः। अहं वारं वारं कथयामि, अद्भुत शिविरम् एतत् शिविरं न। निरन्तरं रामचन्द्रस्य उपरि संस्कृते चर्चा चलिष्यति। इतः अनन्तरम् अस्य अभियानस्य वरिष्ठ संस्कृत प्रचारकः संरक्षकः मम अनुजः शैलेन्द्र सिन्हा महोदयः मुख्य वक्ता रूपेण आगत्य विचारं प्रकटीकरिष्यन्ति। शैलेन्द्र सिन्हा महोदयः। भो सारस्वत समुपासकः विद्वद्वर्ण्यः संस्कृतानुरागिणः च। अद्य अतीव हर्षस्य विषयः अस्ति। वयं सर्वे संस्कृत संभाषण शिविरे मर्यादा पुरुषोत्तम श्रीरामस्य स्मृतौ अस्य शिविरस्य आयोजनं कुर्मः। एकं मर्यादा पुरुषोत्तमस्य विषये महर्षि वाल्मीकिना बहु उक्तमस्ति। तस्य विषये यदि वयं वदिष्यामः तद् केचन शब्दाः एव वदिष्यामः, परन्तु पूर्वं रामस्य स्मरणं कृत्वा अहं वक्तुम् इच्छामि। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् श्रीराम नाम वरानने। एतद् सुब्बी एकदा भगवतः शिवः भगवती पार्वती विष्णु सहस्रनाम पाठं करोति स्म। तदा सः उक्तवान्, भो पार्वती आगच्छ भोजनं करिष्यावः। कारणमस्ति भोजनं शीतलं भविष्यति। तदा सा उक्तवती यत् भो अहं विष्णु सहस्रनाम पाठं करोमि, अतः अहं पाठं त्यक्त्वा विष्णु सहस्रनाम पाठं त्यक्त्वा कथं भोजनं करिष्यामि। तदा शंकरः उक्तवान्, भो पार्वती राम राम वद। राम शब्दस्य एकवारं यदा भवती उक्तवती तदा विष्णु सहस्रनाम फलं
प्राप्स्यसि फलं प्रापयिष्यति भवति। अतः एव शिवस्य मुखात् श्रुत्वा सा राम राम इति द्वयक्षर नाम जपित्वा प्रसन्नो भूत्वा शिवेन सह भोजनं कृतवती। अतः रामस्य नाम महिम्ना किं कथिष्याम्यहं, यदा भगवतः शङ्करः तस्य नाम नीत्वा विष्णुसहस्र नामस्य तुलनां कृतवन्तः। अतः अहं सर्वेषां प्रति उद्बोधनम् एतदेव करिष्यामि यत् भगवतः श्रीरामस्य गुणः अस्माकं कृते एकः प्रेरणाप्रदः अस्ति। सः तस्य जीवनी विषये अस्माकं पूर्ववक्तारः भवत्वान् तस्य किं गुणम् आसीत् तस्य वर्णनं कर्तुम् इच्छामि। इक्ष्वाकु वंशो उत्पन्नः विश्वे राम नाम्ना इति विख्यातः जातः। नियतात्मा सः महान ब्रजशाली द्युतिमान धृतिमान आसीत्। बुद्धिमान स आसीत् एव, परन्तु शत्रु निर्वाणः अपि आसीत्। तस्य महाबाहु कम्बुगृहा आसीत् एव, तस्य विशेषता आसीत्। धर्मज्ञ आसीत् सः, सत्सन्धानः करोति सः प्रजापालकः आसीत्। सः स्वकीय धर्मस्य रक्षार्थम् अनेकानां राक्षसानां संहारः कृतवन्तः। वयं पश्यामः या दृशि पितृभक्ति रामे आसीत् इदानीम् अल्पेव मिलति। पुत्रवात्सल्य भावः, भ्रातृस्नेहः, मित्रभावः, स्वामी भक्ति भावः यादृशी रामः प्रदर्शयति तदा वर्तमान युगे नैव मिलति। एकदार निवेक पत्नी व्रता श्रीरामस्य विशेषता आसीत्। सीतायाः कृते सीता यः तस्य पत्नी आसीत्, यदा सीता वनं गतवती तदापि सः विवाहं राजा भूत्वा अपि विवाहं नैव करोत्। अतः सः प्रजारञ्जकः आसीत्। एतेषां गुणानाम् इतिहासे विख्यातः जातः भगवतः श्रीरामः। अतः अहं केचन श्लोकम् उक्त्वा विरमयितुम् इच्छामि। यत् बहवः जनाः सन्ति। वाल्मीकि रामायणे लिखितमस्ति, सर्वशास्त्रार्थ तत्त्वज्ञ स्मृतिवान् प्रतिभावान् सर्वलोक प्रियः साधु अदीनात्मा विचक्षणः स च सर्वगुणोपेतः कौशल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये धैर्येण हिमवानपि विष्णुना सदृशो विरजे सोमवत् प्रियदर्शनः कालाग्निसदृशः क्रोधे क्षमया पृथिवी क्षमा इति उक्त्वा अहं विरमितुम् इच्छामि। जयतु संस्कृतं, जयतु भारतं, जयतु श्रीरामः। अति सुंदरम मम अनुजः शैलेन्द्र सिन्हा महोदयः वरिष्ठ संस्कृत प्रचारकः संस्कृत भाषायाः उत्थानस्य कृते न सर्वदा तत्परः। अहं हृदयेन न आभारी अस्मि, धन्यवादं न आशीर्वादम् अपि ददामि। सम्यक् रूपेण विचारं प्रकटीकृतवान्, केन प्रकारेण सरल रूपे रामस्य गुणगानं कृतवान्, सस्वर पाठम् अपि कृतवान्। भवन्तः पश्यन्तु, कः कथयति संस्कृत भाषा मृता भाषा। संस्कृत भाषा तु जन्मतः मृत्यु पर्यन्तम् अस्माके संस्कारे सन्ति। अतएव संपूर्ण विश्वस्य कल्याणाय आधुनिको भव संस्कृतं वद अभियानं चलति। न केवलं भारतवर्षे, संपूर्ण विश्वे जनाः वदिष्यन्ति, जने जने गृहे गृहे वदिष्यन्ति जनाः इति अस्य अभियानस्य मूलभावः।
धन्यवादः। इतः अनन्तरम् अहम् इच्छामि एकं गीतं भवेत् रामचन्द्रस्य उपरि श्रीरामचन्द्र न एकं गीतम् उपासना आर्या प्रस्तुति करिष्यति। उपासना आर्या एकं गीतं न गायति रामस्य उपरि अहं जानामि अद्य आगत्य प्रस्तुति करोतु। तत्पश्चात् अग्रे के सन्ति पिंटू महोदय? आदरणीय डॉक्टर अनिल कुमार चौबे महोदय, आदरणीय महेश मिश्र महोदय। ओ सुन्दरम्। एकं गीतानन्तरं न पुनः गीतं भविष्यति बक्सरिया महोदयस्य, अनिल चौबे महोदयस्य, न स तु सुन्दरं गीतं गायति। अतएव न एकं रामचन्द्रस्य उपासना आर्या अस्ति न अस्माकं मध्ये? आम् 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 महोदय। सर्वेषां कृते नमो नमः। अद्य अहं श्रीरामस्तुति गातुमिच्छामि। अति सुन्दरं गीतम् आवश्यकं रामस्तुति। श्रीरामचन्द्र कृपालु भज मन हरण भव भय दारुणम् नव कंज लोचन कंज मुख कर कंज पद कंजारुणम् श्रीराम श्रीराम श्रीरामचन्द्र कृपालु भज मन हरण भव भय दारुणम् नव कंज लोचन कंज मुख कर कंज पद कंजारुणम् श्रीराम श्रीराम गंधर्प अगणित अमित छवि नवनील नीरज सुंदरम पटपीत मानभूतडित रुचि सुचि नौमि जनक सुतावरम श्रीराम श्रीराम भजु दीन बंधु दिनेश दानव दैत्य वंशनि कंदनम रघुनंद आनंद कंद कौशल चंद दशरथ नंदनम श्रीराम श्रीराम तीर मुकुट कुंडल तिलक चारु उदारु अंग विभूषणम् आजानु भुज सर चाप धर संग्राम जित खर दूषणम् श्रीराम श्रीराम इति वदति तुलसीदास शंकर शेष मुनि जन रंजनम् मम हृदय कंज निवास कुरु कामादि खल दल गंजनम् श्रीराम श्रीराम श्रीरामचन्द्र कृपालु भज मन हरण भव भय दारुणम् नव कंज लोचन कंज मुख कर कंज पद कंजारुणम् श्रीराम श्रीराम। धन्यवाद। जयतु भारतम जयतु संस्कृतम्। अति सुंदरम मनः प्रसन्नः सर्वे सदस्याः रामचन्द्रस्य उपरि गीतं श्रुत्वा प्रसन्नाः सन्ति। उपासना आर्या सम्यक् रूपेण लयबद्धद्वारेण गीतं प्रस्तुति कृतवती। एतस्य कृते हृदयेन शुभाशीर्वादः। इतः अनन्तरम् अस्माकं मध्ये संगीत क्षेत्रे महत्वपूर्ण स्थानं मम मित्रम् अनिल चौबे महोदयस्य अस्ति। अनिल चौबे महोदयस्य तु बक्सरिया मम मित्रम्। अतएव संस्कृते नूतन गीतम् आगत्य प्रस्तुति कुर्वन्ति। अहं हृदयेन स्वागतं करोमि अनिल चौबे महोदयस्य। मम मित्रम् आगत्य एकं सुन्दरं गीतं प्रस्तुति करोतु। सदस्याः उत्सुकाः सन्ति गीतस्य कृते।
पलायनं कृतवती कि पलायनं कृतवान् अयि भो बक्सरिया महोदय किमपि कुत्र अस्ति? समस्या हा? आगतवान् किमपि समस्या आगतवान् महोदय ओ पुनः समस्या समीक्ष्यति पुनः आगमिष्यति आम् आम् महोदय आम् महोदय। आगतवान्? न महोदय सम्प्रति न अच्छा आगतवान् आगतवान् महोदय आगतवान्। अहं तु जानामि सः आगमिष्यति एव न न बक्सरिया महोदय अस्ति तर्हि कथम् अतएव सुन्दरं गीतं प्रस्तुतीकरो अनिल चुबे महोदय आगच्छतु स्वागतं हृदयेन स्वागतम् वयं सर्वे बक्सरिया अहं जानामि भवान् अपि बक्सरिया अस्ति अहमपि अस्मि भवान् तु अनिल महोदय तु सर्वे आम् आम् आगच्छतु अनिल चौबे अनिल चौबे महोदय म्यूट् अस्ति उद्घोष आम् स्वागतं महोदय। नमो नमः नमो नमः नमस्कार नमो नमः विशेष रूपेण नमो नमः बक्सरिया महोदय भवतां कृते अपि सुन्दरं सुन्दरं गीतमस्ति जनकपुर नेपाल देशे सीता विवाह गीतम् ध्वनि अस्ति वा? आगच्छति ध्वनि आगच्छति सुन्दरं सम्यक् रूपेण आगच्छति ध्वनि आगच्छति सुन्दररूपेण आगच्छति अद्य जनकपुरस्य मण्डपं बहुशोभनम् सीता तुलगति हरिद्र मन भावनम् अद्य जनकपुरस्य मण्डपं बहुशोभनम् सीता तुलगति हरिद्र मन भावनम् सीता तुलगति हरिद्र मन भावनम् हरित हरित बम्बो कथनं जनकराज्ञः हरित हरित बम्बो कथनं जनकराज्ञः हृदयेऽस्ति सुनयना माता शङ्खध्वनि भवति भवने बहुशोभनम् शङ्खध्वनि भवति भवने बहुशोभनम् सीता तुलगति हरिद्र मन भावनम् सीता तुलगति हरिद्र मन भावनम् धन्यस्ति जनकपुरम् धन्य अस्ति जनकपुरं जाग्रति भाग्यम् भवति सुन्दरश्रियम् अमर सुहागम् धन्य जनकपुर जाग्रति भाग्यम् भवति सुन्दरश्रिया
अमरं शुभागम् अये चतुष्कोण भवति गृहे बहुशोभनम् सीता तो लगते हरिद्रा मन भावनम् अति प्रियशिया यदा प्रेषयामि अति प्रियशियं यदा प्रेषयामि धरातु निचै भवति धरातु निचै भवति प्रकाशति विद्युतः कुत्र गतवान् किमपि पिण्टु महोदय? समस्या आगता। अन्वेषणं करोतु, कुत्र अस्ति पक्सरिया महोदय? नेटवर्क् समस्या आगता महोदय। कोऽपि चिन्ता न स न गायति न तर्हि पलायनं करोति, है न? अतः पलायनं तु इति अन्तर्जालीय समस्या अस्ति, कोऽपि चिन्ता न अन्तर्जालीय माध्यम द्वारेण किञ्चित् लाभः, अधिकाधिक लाभः। कारणं वयं तु अत्र सर्वत्र स्मः। कोऽपि न लक्ष्मणपुरीतः अस्ति, कोऽपि दिल्लीतः, कोऽपि सिलचरतः, आसामतः, मनीषा बोधरा झारखण्डतः अस्ति, न उपासना आर्या बाढतः अस्ति, है न? अंजलि न पाटलिपुत्रतः अस्ति। एतेन प्रकारेण सर्वत्र वयं स्मः। ओ पाटलिपुत्रे अस्ति, तर्हि कोऽपि चिन्ता न। अहं तु जानामि भवती बाढे अस्ति, है न? कोऽपि चिन्ता न। एतेन प्रकारेण न सर्वत्र वयं स्मः। कारणं सर्वत्र, अत्र तत्र सर्वत्र, संस्कृत तु सर्वत्र अस्ति, सम्पूर्ण विश्वे अस्ति। विश्वभाषा भवितुं शक्नोति यदि वयं प्रयासं करिष्यामः इति मम विचारः। इतः अनन्तरं महेश मिश्र अस्माकं मध्ये अस्ति, वरिष्ठ न पत्राचार न वरिष्ठ न पत्रकार महोदय अस्ति, वरिष्ठ न साहित्यकार महोदय अस्ति। एते महोदयाः अपि हृदयेन संस्कृतभाषायाः उत्थानस्य कृते सहयोगं करोति। मम विचारः आगत्य किञ्चित् विचारम्। अनिल सिंह महोदयेन आगतवान्, आगमिष्यति। मुख्यमन्त्री महोदयेन सह न वार्तालापं चलति। अनिल सिंह महोदय कथितवान् मुख्यमन्त्री महोदयेन सह अस्ति। अद्य उपवेशनम् अस्ति। मुख्यमन्त्री महोदय। तत्पश्चात् समाप्तं भविष्यति, स स्वयमेव आगमिष्यति कथितवान् महेश मिश्र महोदय। सर्वेषां नमो नमः। नमो नमः। श्री रामचंद्र के स्मरण पर एक डॉक्टर मिथिलेश कुमारी रचित एकम गीतम प्रस्तोमि। सुंदर। रामोभिरामस्य सुखधाम्ना नाम्नाय सुवृत्तञ्च व्यक्तीकृतम् आत्मा सैष लोकस्य परमात्मा येन परमार्थ तत्त्वं समीक्षीकृतम् येन परमार्थ तत्त्वं समीक्षीकृतम् यत् परित्यज्य राजस्य तद्वैभवम् काननं सेवितं तेन पितुराज्यया कष्टकाकेण पन्था गृहीतस्तथा प्रतिफलं चागता यातना दुस्सहा किन्तु चैवं विगलितं विचलितं न वा आगतं यक्ष कष्टं तदङ्गीकृतं येन परमार्थ तत्त्वं समीक्षीकृतं दण्डकारण्य मध्ये हृता जानकी तत्क्षणं तस्य चित्ते स्थिता खिन्नता तेन पृष्टा पुनर्वीरशोवल्लता कुत्र सीतेति सा किंगता यो हि भगवान् धाता विधाता स्वयं तेन नररूपमेवं समीक्षीकृतं
येन परमार्थतत्त्वं समीक्षीकृतं भावनाया वरं तच्च कर्तव्यमि भ्रातृभावेन शुभकर्म सम्पादनं साधुता शीलता शूरता वीरता लक्षिता प्रतिपदं सत्य संस्थापनं रामयासीद राजा प्रजापालनं तस्य ह्रादर्श रूपे सदा स्वीकृतं ये आत्मा सैष लोकस्य परमात्मा येन परमार्थ तत्त्वं समीक्षीकृतं येन परमार्थ तत्त्वं समीक्षीकृतं। अंत में अभी आप भारद्वाज पेज मिले, उनकी भी 2 पंक्तियां स्मरण आ गई मुझे कि जिसके मन में देशभक्ति का पावन सपना होता है, जिसके मन में देशभक्ति का पावन सपना होता है, श्री राम सा उसको सारा जीवन तपना होता है, श्री राम सा उसको सारा जीवन तपना होता है। जयतु श्री राम, जयतु संस्कृतम, जयतु भारतम। सर्वेषां नमो नमः। अति सुंदरम महेश मिश्र महोदयः सम्यक् रूपेण न गीतद्वारा विचारं प्रकटीकृतवान् विशिष्ट अतिथिरूपेण। सम्प्रति अस्माकं मध्ये बक्सरिया महोदयः आगतवान्, किञ्चित् पूर्वं पलायनं कृतवान् न अन्तर्जालीयद्वारेण पुनः आगमनम् अभवत्। गीतं शेषः अस्ति किम् बक्सरिया महोदय? अस्ति पिंटू महोदय? आम् आं महोदय तु अस्ति। न महोदय तु अस्ति, म्यूट् अस्ति महोदय। म्यूट् त्यागं करोतु। आम् अनिल महोदय आगतवान्? उद्घाटनं कुर्वन्तु। आम् आं महोदय तु अस्ति। अनिल चौबे महोदय। आम् आं महोदय। किञ्चित् समस्या अस्ति महोदय। समस्या अस्ति। अच्छा, अन्य ये सदस्याः कोऽपि अस्य उपरि वक्तुम् इच्छति? शिविर सदस्याः अस्मिन् अस्माकं मध्ये के सन्ति किञ्चित् विचारं प्रकटीकर्तुम् इच्छति? अच्छा, मम इच्छा अस्ति पिंटू महोदय एव पूर्वं विचारं प्रकटीकरोतु, कारणम् अन्तिम समय आगमिष्यति अनिल सिंह महोदय, तर्हि सः करिष्यति न, अतः पूर्वं भवान् एव करोतु किञ्चित् विचारम्। धन्यवादः। अत्र आभासे पटले उपस्थितः मम गुरुवर्यः परमादरणीयः डॉक्टर मुकेश कुमार ओझा महोदय, श्री शैलेन्द्र सिन्हा महोदय, धर्मेन्द्र त्रिपाठी महोदय, उग्रनारायण झा महोदय, डॉक्टर रागिनी वर्मा महोदय, अन्य सर्वे शिविर सदस्याः, सर्वेषां प्रति अहम् अभिनन्दनं साधुवादं धन्यवादं नमस्कारं करोमि। अद्य अति हर्षस्य विषयः वर्तते। अद्य प्रभु श्रीरामस्य स्मृति 10 दिशात्मक संस्कृत संभाषण शिबिरस्य उद्घाटन समारोह वर्तते। अस्मिन् मासे अयोध्या स्थित नवनिर्माण भव्य मंदिर मध्ये मर्यादा पुरुषोत्तम श्री रामस्य प्राण प्रतिष्ठा भविष्यति। अति पावन मासः वर्तते। तस्य उपलक्ष्यः एतत् षोडश शिबिरं प्रचलति। वयम् अति सौभाग्यशालिनः अस्मः। वयं साक्षात् द्वारेण प्रत्यक्ष प्रमाण द्वारेण प्रभु श्री राम मंदिरस्य निर्माणं प्रत्यक्षं कुर्वन्ति। एतत् ईश्वरस्य कृपा अस्ति। वयं जानीमः एतत् मन्दिरं निर्माणस्य पृष्ठतः अनेकाः जनाः योगदानं वर्तन्ते। न केवलम् एक व्यक्ति द्वारेण, संपूर्ण मानव जाति द्वारेण प्रयास द्वारेण मन्दिरस्य निर्माणं भवति। अस्माकं मर्यादा पुरुषोत्तम उपरि ग्रन्थम् अस्ति। आदि काव्ये वयं वदामः रामायणम्।
अत्र द्वौ शब्दौ स्तः, एकं रामः, द्वितीयम् आयनम्। इतस्य सन्धि वर्तते। इतस्य अर्थः किमस्ति? राम शब्दं वयं जानीमः, यतः राम प्रभु श्रीरामः नाम अस्ति। आयनम् अर्थस्य अस्ति जीवनं, चरितम्, अर्थात् सम्पूर्ण अर्थं किमस्ति? रामस्य जीवनं, रामस्य आयनं, रामायणम्। वयं जानीमः एतस्य रचनाकारः कः अस्ति? महर्षि वाल्मीकिः। महर्षि वाल्मीकि पूर्वे तो डाकू आसीत्, किन्तु रामायणं रचनं कृत्वा महर्षि आदि कवि वाल्मीकि अभवत्। ये महाकवि अभवत्, ये निश्चयेन प्रभु श्री रामस्य उपरि रचना कृतवान्। तेषु अस्माकं कुलगुरु महाकालिदासः, एषः महोदय रघुवंशं लिखितवान्। इतः अनन्तरं महाकवि भासः, एषः महाकवि भासः अपि रामस्य उपरि रचनां कृतवान्। महाकवि भवभूति, वयं जानीमः एतत् पूर्वम् अस्माकं महाकवि भवभूति उपरि शिबिरम् अभवत्। बाबा तुलसीदासः, वयं जानीमः अस्माकं रामचरितमानसः अति पवित्र ग्रन्थः। यदि वयं सम्पूर्ण रामस्य जीवनम् अन्वेषणं कुर्वन्ति, तर्हि अनेकाः दृष्टिकोणाः वयं प्राप्तुं कर्तुं शक्नुमः। रामः आदर्शरूपेण वर्तन्ते एकपत्नीव्रतः, भ्रातुः आदर्शः, मित्रस्य आदर्शः, पुत्रस्य आदर्शः, धर्मस्य आदर्शः, अनेकाः रूपाणि सन्ति। यदि एकः अंश उपरि, एकः रूपम् उपरि यदि वयम् अनुकरणं कुर्वन्ति, तर्हि अस्माकं जीवनं निश्चयेन सफलं भविष्यति। रामः चत्वारि भ्रातारः सन्ति। एतस्य आध्यात्मिक अर्थः किम् अस्ति? रामः त्रयः भ्रातारः किमर्थं न अभवत्? चत्वारः किमर्थम् अभवत्? तेषु सुधांशु त्रिवेदी महोदय अति सूक्ष्म दृष्टि दत्तवान्। चत्वारः भ्रातारः सन्ति, एतस्य अर्थः किम् अस्ति? अर्थः अस्ति, वयं जानीमः अस्माकं भारतीय संस्कृति मध्ये चत्वारः पुरुषार्थाः वर्तन्ते। प्रत्येकः भ्रातः एकं पुरुषार्थः वर्तन्ते। यथा वयं जानीमः पुरुषार्थः धर्म, अर्थ, काम, मोक्षः। चत्वारः भ्रातारः साक्षात् रूपेण चत्वारः पुरुषार्थाः वर्तन्ते। अति आध्यात्मिकः दार्शनिकः बिन्दवः सन्ति। रामायणं न केवलं भारतस्य कृते आवश्यकम्, अपि तु अन्य सम्पूर्ण विषये कृते आवश्यकम् अस्ति। वयं जानीमः केवलं रामायणं भारतदेशे प्रचलितः अस्ति, एतत् सम्यक् नास्ति। विदेशे अपि अति प्रसिद्धः ग्रन्थः अस्ति। वयं जानीमः अस्माकं पड़ोसी देशः अस्ति थाईलैंड मध्ये रामकीयेन एतत् ग्रन्थः रामस्य सम्बन्धितः अस्ति। इतः अनन्तरं खोतानी रामायणं, तिब्बती रामायणं, सेरी रामायणम्, अनेकानि रामायणं विदेश मध्ये अपि प्रचलिताः सन्ति। अन्ते अहम् एकं गीतं गायामि। गीतस्य शीर्षकः अस्ति मृदपि चन्दन अस्मिन् देशे। एतस्य गीतस्य रचनाकारः श्री जनार्दन हेगड़े महोदयः। मम ध्वनि आगच्छति महोदय? आगच्छति। आम्, धन्यवादः महोदय।
मृदपि चंदन अस्मिन् देशे ग्रामो ग्राम सिद्धिवनम् यत्र च बाला देवी स्वरूपा बाला सर्वे श्रीरामा बाला सर्वे श्रीरामा हरि मंदिर मिद अखिल शरीरम धन शक्ति जन सेवाय यत्र च क्रीडाए वन राजा धेनुर्माता परम शिवा धेनुर्माता परम शिवा नित्यं प्रातः शिव गुणगानं दीपनुते खलु शत्रुपरा मृदपि चंदन अस्मिन् देशे ग्रामो ग्राम सिद्ध्यवनम् यत्र च बाला देवी स्वरूपा बाला सर्वे श्रीरामा बाला सर्वे श्रीरामा भाग्य विधायि निजार्जित कर्म यत्र श्रम श्रियमर्जयति त्याग धनानां तपो निधीनां गाथां गायति कविवाणी गाथां गायति कविवाणी गंगा जलमिव नित्य निर्मलं ज्ञानं संसति यतिवाणी मृदपि चंदन अस्मिन् देशे ग्रामो ग्राम सिद्ध्यवनम् यत्र च बाला देवी स्वरूपा बाला सर्वे श्रीरामा बाला सर्वे श्रीरामा यत्र हि नैव स्वदेह विमोह युद्धे रतानां वीराणां यत्र हि कृषकः कार्यरतं सन् पश्यति जीवन साफल्यम पश्यति जीवन साफल्यम जीवन लक्ष्यम नहीं धन पदवी यत्र च पद शिव पद सेवा मृदपि चंदन अस्मिन् देशे ग्रामो ग्राम सिद्ध्यवनम् यत्र च बाला देवी स्वरूपा बाला सर्वे श्रीराम बाला सर्वे श्रीराम। धन्यवाद। जयतु संस्कृतं धन्यवाद। अति सुंदरम अति सुंदरम। धर्मेन्द्र पति त्रिपाठी महोदयः भवान् एकवारम् अनिल सिंह महोदयेन सह वार्तालापं करोतु कदा आगमिष्यति अहं तत् पूर्वम् एव विचारम् अहं किञ्चित् प्रकटीकरोमि न। सुन्दरम्। सर्वे तु सम्यक् रूपेण उक्तवन्तः सम्यक् रूपेण विचारं प्रकटीकृतवन्तः। रामचन्द्रस्य उपरि चर्चा चलति परन्तु वयं जानीमः शिबिरे संस्कृत सम्भाषणस्य कृते अपि वयं प्रयासं करिष्यामः। अद्य तु उद्घाटन समारोह अस्ति अतएव ये सदस्याः सन्ति प्रथमवारे वा द्वितीयवारे चिन्ता न करणीया। श्वः प्रारम्भे अहं करिष्यामि अध्यापनस्य कृते। अस्माकं मित्राणि अद्य सम्यक् रूपेण विचारं प्रकटीकृतवन्तः। वयं जानीमः रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। यथा वेदे परम तत्त्वस्य वर्णनं मिलति या अस्ति तथैव वाल्मीकि रामायणे श्रीरामचरितस्य वर्णनं मिलति। परम पुरुषस्य दशरथनन्दस्य श्रीरामस्य चरितस्य सम्यक् रूपेण न वेद इव वाल्मीकि रामायणे उपलब्धम् अस्ति। वाल्मीकि रामायणस्य वयं जानीमः वेद तुल्यः एव ग्रन्थः भारतीय समाजे प्रतिष्ठा प्राप्तम् अस्ति। आस्तिक जनाः तु रामायणं प्रति पूर्णरूपेण समर्पितं। रामायण मूल ग्रन्थम् अस्माकं रामचरितस्य कृते। रामायणस्य प्रकृति चित्रम् अति सुन्दरम्। संवादः तु सर्वाधिक सुन्दरम्। रामायण मध्ये हनुमानस्य वार्तालापस्य कुशलता अति मनोनुकूलम्। श्रीरामस्य प्रतिपादन शैली दशरथस्य संभाषण पद्धति अयोध्याकाण्ड द्वितीय सर्गे वयं पश्यामः यत्र
यत्र तत्र रावणस्य कथनम अपि अयोध्याकाण्डस्य 2 सर्गे न अति मनोहरम अति सुंदरम कथनम। त्रिजटायाः स्वप्नः श्रीरामस्य यात्राकालिकः मुहूर्तविचारः विभीषणद्वारेण लङ्कायाः अपशकुनानां वर्णनं ज्योतिर्विज्ञानस्य व्यापकस्य समर्थकः। अर्थात रामायण मध्ये ज्योतिष उपरि अधिकं ज्ञानं मिलति। युद्धकाण्डस्य 91 सर्गे आयुर्विज्ञानस्य अपि बृहद्रूपेण चर्चा। तन्त्रज्ञानस्य उपरि अपि रामायणे चर्चा अस्ति। वयं तु जानीमः मेघनादस्य विजयः तु तन्त्रमूलकस्य एव कारणम्। रावणः अपि तन्त्रस्य न अधिकाधिक समर्थकः या ज्ञातारः आसन्। रावणः कारणं तस्य ध्वजोपरि नरसिरकपालस्य चिह्नम् आसीत्। नरसिरकपालस्य चिह्नं रावणस्य ध्वजस्य उपरि आसीत्। इत्थं वयं पश्यामः यत् अस्मिन् रामायणे ज्योतिषतन्त्र आयुर्वेद शकुन आदि शास्त्राणां प्राचीनता समीचीनता ज्ञातं भवति। वस्तुतः आस्तिक दृष्ट्या सम्यक् रूपेण वर्णितम् अस्ति। अर्थात न केवलं रामायणे रामचरितस्य चर्चा, रामस्य चर्चा तत्तु अस्ति एव, रामस्य गुणस्य तु, परन्तु केन प्रकारेण इतः पूर्वम् अनेके सदस्याः उक्तवन्तः केन प्रकारेण न तस्य जीवनस्य न केवलं भ्रातरं प्रति अपि तु सेवकं प्रति सः स्नेहं करोति स्म। अतएव अस्माकं न ग्रन्थ मध्ये रामायणं तु सर्वाधिकम् आदर्श ग्रन्थम्। रामायण यदि चर्चा न कुत्रापि भविष्यति तर्हि तु सुन्दरं न। अतएव प्राण प्रतिष्ठायाः अवसरे वयं रामस्य चर्चा कुर्मः इति गौरवस्य विषयः। इति प्रकारेण अहं किञ्चित् अल्परूपेण चर्चा कृतवान्। कारणम् अत्र अनेके विद्वांसः जनाः सम्यक् रूपेण रामस्य उपरि चर्चा कृतवान्। अतएव एकं मधुरं गीतं भवेत्। तत्पश्चात् पुनः अग्रे अनिल सिंह महोदय आगतवान् अस्माकं मध्ये। महोदय उपवेशनं तु समाप्तं जातं, किन्तु उपवेशनानन्तरं सम्प्रत्यपि कार्यालये अस्ति। उपवेशनस्य मिनिट्स् इति सृजनं कारयति। अद्य सः प्रतिभागं न कर्तुं शक्नोति। कारणं मया सह वार्तालापम् अभवत्। सः अपि कथितवान् यदि समय मिलिष्यति तर्हि आगमिष्यामि। कारणं मुख्यमन्त्री महोदयेन सह यदि वार्तालापं भवति तर्हि समस्या भवति अधिकं। कोऽपि चिन्ता न इति गौरवस्य विषयः। सः महोदयः तु निरन्तरम् आगच्छति, उद्घाटन रूपेण आगच्छति, सर्वदा अस्माकं मध्ये एव भवति। अहमपि श्वः राजकीयकार्येण काशी गमिष्यामि, तर्हि अहमपि प्रतिभागं कर्तुं न शक्नोमि। श्वः केवलं श्वः। अति सुन्दरम्, अति सम्यक्, कोऽपि चिन्ता न। अहम् अपि अध्यक्षीय भाषणम् अपि सम्प्रति किञ्चित् वाक्यं द्वारेण कथितवान्। इतः अनन्तरं कारणं समयः अपि 10 वादनम् अभवत्। महोदय आगतवान्। नमो नमः महोदय, स्वागतम्। इति अस्माकं कृते सौभाग्यः। कारणं यदि कार्यं सुन्दरं भवति तर्हि तु विघ्नबाधा न आगच्छति। कथं न आगच्छति अस्माकं मध्ये। अहम् अति प्रसन्नः। अहं हृदयेन अनिल सिंह महोदयेन स्वागतं करोमि। चर्चा अपि चलति, अनिल सिंह महोदय आगच्छति वा न आगच्छति, परन्तु उद्घाटनकर्ता प्रधान संरक्षक महोदयस्य तु न प्रेरणा निरन्तरं मिलति। अहं हृदयेन स्वागतं करोमि अनिल सिंह महोदय, अस्य कार्यक्रमस्य उद्घाटनकर्ता प्रधान संरक्षकः विशेष सचिव उत्तर प्रदेश सर्वकारे। हृदयेन स्वागतम्। आगत्य उद्घाटन विचारं भवान् प्रकटीकरोतु। अनिल सिंह महोदय। अत्र समुपस्थितां मुकेश ओझा महोदय, अनिल चौबे महाभाग, मिथिलेश महाभाग, पिंटू महोदय,
बीपी त्रिपाठी महोदय, सर्वे संस्कृतानुरागिणः विद्वांसः च अतीव हर्षस्य विषयः यत् अस्माकं शिबिरमिदं भगवता रामचन्द्रस्य स्मृतौ आयोजितं वर्तते। अस्मिन् वर्षे भगवता रामचन्द्रस्य प्राणप्रतिष्ठा अयोध्यायां भवति। एतत् आधृत्य सर्वत्र उत्साहः दृश्यते। अस्मिन् अवसरे अस्माकं संस्कृतसम्भाषण शिबिरम् अतीव महत्वपूर्णं, तथा च अस्मिन् मर्यादा पुरुषोत्तम श्रीरामचन्द्रस्य जीवनादर्शम् आधृत्य अपि परिचर्या सम्यक् रूपेण भविष्यति, यस्मिन् वयं ज्ञास्यामः यत् कथम् अस्माकं जीवनं सम्यक् रूपेण व्यतीतं कर्तुं शक्यते। वयं जानीमः यत् महर्षि वाल्मीकि आदि कवि वर्तते, तथा च अस्माकं रामायणं प्रथमं काव्यमस्ति, यत् ऐतिहासिक महाकाव्यं रामायणमेव परवर्ती अनेक महाकाव्यानाम् उपजीव्यत्वेन वर्तते। तथा च रामायणे अस्माकं सर्ववेदानां साररूपः वर्तते। अस्माकं मर्यादा पुरुषोत्तम श्रीरामचन्द्रस्य जीवनम् आधृत्य अस्माकं कृते जीवनस्य सम्यक् रूपेण कथं चालयेत् इति शिक्षां प्रदत्तं वर्तते। अतः अस्मिन् शिबिरे सर्वे सदस्याः संस्कृतं तु पठिष्यन्ति एव, संस्कृतस्य अभ्यासं करिष्यन्ति एव। तेन सह एव भगवतः रामचन्द्रस्य जीवनादर्शम् उपरि अपि परिचर्यां सम्यक् रूपेण करिष्यन्ति, तथा च रामस्य आदर्शात् प्रेरणां गृहीत्वा वयम् अस्माकं जीवनं सम्यक् रूपेण कर्तुं प्रयासः करिष्यामः। सौभाग्यविषये यत् अस्माकं शिबिरं प्रतिशिबिरम् एकस्य महापुरुषस्य स्मृतौ सम्यक् रूपेण आयोजितं भवति। अनेन सर्वे प्रेरिताः भूत्वा अग्रे शिबिरे अपि आगच्छन्ति। निरन्तरम् अस्माकं प्रगतिः अग्रे सरति। मम शुभकामना वर्तते यत् भगवतः श्रीरामस्य कृपया अस्माकं संस्कृतसम्भाषण शिबिरं भविष्यत्काले अपि सम्यक् रूपेण प्रचलिष्यति, तथा ये अपि प्रतिभागिनः सन्ति सर्वेषां कल्याणं भविष्यति, तथा भगवतः कृपा प्रसाद पात्राः सर्वे भविष्यन्ति इति अहं कामये। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्। अति सुंदरम संक्षिप्त रूपेण भगवान रामस्य उपरि सम्यक् रूपेण चर्चा कृतवान्। इतः पूर्वं चर्चा भवति अनिल सिंह महोदय आगच्छति वा न आगच्छति, कारणं न मुख्यमंत्री महोदयेन सह वार्तालापं पूर्वं चलति, परन्तु भवान् यदि आगच्छति तर्हि शिबिरसदस्यानां मध्ये उत्साहवर्धनं भवति। वयं सर्वे अति प्रसन्नाः। अतएव एतेन प्रकारेण कार्यं भवति तर्हि कथं न सम्पूर्ण विश्वे मानव कल्याणस्य संस्कृत भाषायाः उत्थानं भविष्यति इति तु श्री रामचन्द्रस्य एव कृपया यत् षोडश शिबिरे सर्वाधिक संख्या न सन्ति शिबिर सदस्यानां कृते। इतः अनन्तरं न धन्यवाद ज्ञापनं किरण प्रकाश महोदय अस्ति नास्ति, तर्हि उपासना आर्या धन्यवाद ज्ञापनम् अद्य करिष्यति। सर्वेषां कृते नमो नमः। अद्य आधुनिको भव संस्कृतं वद अभियानस्य अन्तर्गते मर्यादा पुरुषोत्तम श्रीरामचन्द्रस्य स्मृति 10 दिवसात्मक अन्तर्राष्ट्रीय संस्कृत सम्भाषण शिबिरस्य उद्घाटन समारोह अस्ति। सर्वप्रथमम् अस्य शिबिरस्य मङ्गलाचरणद्वारेण प्रारम्भम् अभवत्। उग्रनारायण झा महोदय मङ्गलाचरणं प्रारम्भं कृतवान्। तत्पश्चात् स्वागत भाषण डॉक्टर रागिनी वर्मा महोदय द्वारेण स्वागत भाषणम् अभवत्। अस्य शिबिरस्य प्रधान संरक्षक डॉक्टर अनिल कुमार सिंह महोदय भवान् सर्वदा शिबिरे आगत्य सर्वे शिबिर सदस्याः कृते उत्साहवर्धनं विचारं प्रकटीकृतवान्। एतस्य भवन्तं प्रति अहं हृदयेन धन्यवादं करोमि। अस्माकं राष्ट्रीय अध्यक्ष महोदय डॉक्टर मुकेश कुमार ओझा महोदयं प्रति अहं धन्यवादं करोमि।
वरिष्ठ संस्कृत प्रचारक शैलेंद्र सिन्हा महोदय, डीपी त्रिपाठी महोदय, महेश मिश्र महोदय, अनिल कुमार चौबे महोदय प्रति अहं धन्यवादं करोमि। अन्य सर्वे शिविर सदस्यां प्रति अहं धन्यवादं करोमि। अस्माकं राष्ट्रीय संयोजक महोदय पिंटू कुमार महोदय प्रति अहं धन्यवादं करोमि। रागिनी वर्मा महोदय प्रति धन्यवादं करोमि। उग्र नारायण झा महोदय प्रति अहं धन्यवादं करोमि। धन्यवादः। सुन्दरं सुन्दरं। दीप्ति त्रिपाठी महोदय अपि अस्माकं मध्ये अस्ति इति अहं हृदयेन आभारी अस्मि। दीप्ति त्रिपाठी महोदया सा आगतवती, मम ज्ञानं न आसीत्, परन्तु न सा महोदया अपि सम्यक् रूपेण संस्कृतं जानाति न। इतः अनन्तरं प्रमोद प्रदीप श्रीवास्तव महोदय अस्ति? नास्ति महोदय। तर्हि भवान् एव ऐक्यमन्त्रं करोतु पिण्टु महोदय। एकमन्त्रद्वारेण अद्य उद्घाटनसमारोहस्य पूर्णतः अहं करोमि। अथ एकमन्त्रम्। यं वैदिका मन्त्रदृशा पुराणा इन्द्रं यमं मातरिष्वानमाहो वेदान्तिनो निर्वचनीयमेकं यं ब्रह्म शब्देन विनिर्दिशन्ति दैवायमीशं शिवेत्यवोचन् यं वैष्णवा विष्णुरिति स्तुवन्ति बुद्धस्तथा अन्येति बौद्धजैन तत्श्रीयकालेति च सिक्खसन्तः तातेति केचित् कतिचित् कुमार स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशितारं स एक एव प्रभुरद्वितीयः स एक एव प्रभुरद्वितीयः। ओम शांति शांति शांति। अति सुंदरम सम्यक् रूपेण शिबिरम् उद्घाटन समारोह अभवत्। मम अहम् एकम् अनुरोधं करोमि। ये शिविर सदस्याः प्रथम वा द्वितीयवारः आगतवन्तः सन्ति ते स्वः अवश्यमेव आगच्छन्तु। अद्य उद्घाटन समारोहः आसीत्, अतएव सर्वे सदस्याः संस्कृते एव उक्तवन्तः। स्वः न संभाषणस्य कृते ज्ञानं मिलिष्यति, अतएव चिन्ता न करणीया। शनैः शनैः संस्कृतवदनस्य कृते अभ्यासः भविष्यति, लाभः मिलिष्यति, चिन्ता न करणीया। हृदयेन न पुनः सर्वेषां कृते अहं धन्यवादं ज्ञापयामि, ये न आभारं प्रकटीकरोमि। सर्वे सदस्यानां प्रति विशेष रूपेण करोमि, ये निरन्तरं शिबिरे आगच्छन्ति, आगत्य संस्कृत वदनस्य कृते न केवलं प्रयासं कुर्वन्ति, वदन्ति अशुद्धं शुद्धं शनैः शनैः सुधारं भविष्यति, चिन्ता न करणीया। निरन्तरं शिबिरे आगमनम् 11 दिनाङ्कतः 21 दिनाङ्क प्रतिमासे चलति इति सौभाग्यशालिनः वयं स्मः यत् न श्री रामचन्द्रस्य उपरि शिबिरं चलति, रामचन्द्रस्य उपरि चर्चा भविष्यति। निरन्तरं संस्कृतवदनस्य कृते अहं सरलरूपेण ज्ञानं दास्यामि, चिन्ता न करणीया। जयतु भारतं, जयतु संस्कृतं। सर्वे आगच्छन्तु। यदि प्रतिदिनं भवन्तः आगमिष्यन्ति तर्हि शिबिरस्य प्रमाणपत्रम्, अन्ते पुरस्कारम् अपि, रामचन्द्रस्य उपरि अन्तिमे किञ्चित् वदनं प्रतिदिनम् अत्र भाषा भविष्यति। अहं हृदयेन प्रसन्न अस्मि। अस्मिन् शिबिरे सर्वाधिक संख्या 53 संख्या अस्ति न। अस्मिन् शिबिरे 53 संख्या अद्य 38-40 संख्या आसीत्। अतएव अति सुन्दरम्। अहम् एतस्य कृते विशेषरूपेण पिण्टु महोदयं प्रति, अन्य पूर्ण सदस्यानां प्रति, नाम तु अधिकं न, कारणं अधिकाः सदस्याः सन्ति। ये महेश मिश्रः अस्ति, या अनिल सिंह महोदय, मम मित्रं धर्मेन्द्रपति त्रिपाठी, अनिल चौबे बक्सरिया महोदय, एतान् सर्वे पूर्व पटना विश्वविद्यालये वयं पठितवन्तः स्मः। अतः चिन्ता न करणीया। स्वागतं, हृदयेन स्वागतं शिबिरे। निरन्तरम् आगच्छन्तु। प्रतिदिनं रामस्य उपरि चर्चा भविष्यति। अहं पुनः एकवारं
संपूर्ण शिविर सदस्यानां प्रति, मित्राणां प्रति, अन्य विशिष्ट अतिथीनां प्रति हृदयेन आभार व्यक्तं करोमि। मम इति सौभाग्यः, अहं तु प्रशिक्षकः न, मम सौभाग्यः सर्वे सदस्याः हृदयेन संस्कृत भाषायाः कृते न सहयोगं कुर्वन्ति। विशेषरूपेण रागिनी वर्मा महोदया न निरन्तरम् आगच्छति, अतएव पुनः पुनः अहं हृदयेन धन्यवादं ज्ञापयामि। नमो नमः, शुभरात्रि, पुनः स्वमेलनं भविष्यति, सर्वे सदस्याः आगच्छन्तु इति एतत् शिबिरम् अद्भुत शिबिरं भविष्यति। डिम्पल महोदयं प्रति अहं धन्यवादं ज्ञापयामि। सुन्दरं, नमो नमः। नमो नमः सर्वेषां कृते नमो नमः, शुभरात्रि, पुनः मिलामः। नमो नमः। जय सिया राम। सिया राम मैं सब जग जानी, करूं प्रणाम जोगी जोरी कर पानी। रामनाथ पांडे, सर्वे सदस्याः सन्ति, वयं जानीमः न, अत्र लिस्ट प्रेषणं करिष्यति पिंटू महोदय न, सम्यक् रूपेण कार्यं भविष्यति। नमो नमः। नमो नमः सर्वेषां कृते नमो नमः। शबनम महोदय अपि न ध्यानं ददाति, अतएव संपूर्ण भारत विशेष रूपेण जयन्त न सर्वकारं प्रति बंगाल पक्षतः 15 सदस्याः सन्ति इति गौरवस्य विषयः। बंगाल पक्षतः अस्ति इति गौरवस्य, पाटलिपुत्रतः अपि सन्ति। सुन्दरं। प्रियतोष महोदय न कथयन्तु न, सर्वं सुन्दरम्। गुरु महोदय आगतवान् जयन्त सर्वकारस्य न आगतवान् अद्य। किमपि समस्या अस्ति? भवान् तु ध्यानं ददाति पिंटू महोदय, अतएव अहं प्रसन्नः। सुजाता घोषः किं सुन्दर सम्यक् अस्ति? अच्छा, विजय लक्ष्मी वाजपेयी महोदय कुतः अस्ति भवती, कुतः आगतवती? असमतः अस्ति महोदय, चत्वारि सदस्याः असमतः अस्ति। शर्मा अस्मि। अच्छा सुन्दर। हाँ, स्वपरिचय भविष्यति सर्वेषां। स्वपरिचय मध्ये अहं परिचय करिष्यामि न। अति सुन्दरम्, अहम् अति प्रसन्नः। नमो नमः सर्वेषां कृते। नमो नमः, शुभरात्रि। शुभरात्रि।